अनुतुकरसः तर्हि अनुतुकरसः अर्थः न ग्रहणीयः। किन्तु पराजेः विरोधी यः अर्थः, उत्कर्षस्य विरोधी यः अर्थः अनुतुकरसः, सः विरोधी अर्थः अत्र न स्वीकरणीयः विद्यते। किन्तु यद् कष्टं यच्च न सोढव्यं यच्च न सोढुं शक्नोति जनः सः एव अत्र पराजयः। अतएव अग्रे उक्तम् असोढः सः धातु वर्तते, सः धातोः अक्ता प्रत्यय कृते सति सोढः इति रूपं निष्पद्यते और न सोढः असोढः। सोढः सहनं कर्तुं शक्यते, असोढः सहनं न कर्तुं शक्यते इति असोढः। अर्थात यह पराजयः सहतुं यह पराजयः सहनं न कर्तुं यस्य पराजयस्य सहनं न कर्तुं शक्यते सः एव अत्र पराजयपदेन स्वीकर्तव्यः। पराजयपदजन्यः यः अर्थः तदर्थः सः एव स्वीकरणीयः यः अनुत्कर्षः जनाः न सोढुं शक्नुवन्ति। एवं रीत्या सूत्रस्य अर्थः भवति परापूर्वस्य जयतेः प्रयोगे असोढः अर्थात यो अर्थः सोढुं न शक्यते तस्मिन् अर्थे अपादान संज्ञा भवति। उदाहरणमस्ति तदेव विवरणे लिखितं उपनेत्रं कुत्र अस्ति तदेव विवरणे लिखितं पराजेः प्रयोगे असह्य अर्थः अपादानं स्यात्। असह्य अर्थः असह्य अर्थः इति अपादानपदस्य अर्थः असोढः इति पदस्य अर्थः। उदाहरणमस्ति अध्ययनात् पराजयते, तो देवदत्तः अध्ययनात् पराजयते। अनेकानि कष्टानि भवन्ति, कानिचित् कष्टानि जनाः सोढुं शक्नुवन्ति, कानिचित् कष्टानि भवन्ति यत् जनाः सोढुं न शक्नुवन्ति। अध्ययन अध्यापन प्रसंगे अध्ययनात् यः पराजयः विद्यते सः पराजयः सोढुं जनाः न शक्नुवन्ति। यद्यपि प्रसंगः नास्ति किन्तु एकं प्रसंगम् अत्र स्मरामि श्रावयामि च। मया श्रुतं स्व अध्ययन काले यद् एके महान्तः विद्वांसः आसन् एवं भूतं वैलक्षण्यं वैदुष्यस्य एवं भूतं वैलक्षण्यम् आसीत् तेषां पार्श्वे यदि कश्चनपि जनः तान् पराजयितुं न शक्नोति, किन्तु एकस्यां विद्वत्सभायाम् अन्यः कश्चन विद्वान् तां पराजितवान्, तो यदा सः उत्तरं न दत्तवान् अतः स्वकीयं पराजयं स्वीकृतवान्, तो पराजयं संस्मर्य एव तेषां मृत्युः जाता। तो तदानीन्तनकाले जनाः पृष्टवन्तः यत् किमर्थम् एवं जातं। तैः उक्तं यत् सर्वाणि अपि कष्टानि अहं सोढुं शक्नोमि, किन्तु यदि अध्ययनात् यदि शास्त्रार्थे कश्चन मां पराजयति चेत् तद् कष्टम् अहं सोढुं न शक्नोमि। अतएव मन्ये इदमेव प्रसंगं मत्वा इममेव प्रसंगं मत्वा दीक्षितेन उदाहरणं दत्तं देवदत्तः अध्ययनात् पराजयते। अर्थात अध्ययनम् उद्दिश्य यः पराजयः विद्यते, यः अनुत्कर्षः विद्यते, सः अनुत्कर्षः जनाः ये विद्याभ्यासिनः सन्ति, ये विद्याविलासिनः सन्ति, ते तदुद्दिश्यं पराजयं न सोढुं शक्नुवन्ति। अतः अत्र असोढः अर्थः विद्यते। तो असोढः अर्थः असोढे अर्थे अध्ययन शब्दस्य अपादान संज्ञा जाता, अपादानम् उद्दिश्य च पंचमी विभक्ति जाता।
अध्ययनात् पराजयते अतएव लिखितं ग्लाययति इत्यर्थः। अग्रे उक्तम् असोढः इति किम्? अर्थात यथा पूर्वं मया उक्तं यद् बहूनि कष्टानि भवन्ति, यानि कष्टानि येषां कष्टानां केचन जनाः सोढुं शक्नुवन्ति, केचन जनाः च सोढुं न शक्नुवन्ति। विचार्यतां भवतु मध्यद्वये विवादः युद्धो वा भवतु मध्य जनद्वये मध्ये एकः यदि मल्लयुद्धे पराजयः भवति, एकस्य मल्लयुद्धे पराजयो भवति, अपरस्य च जयः भवति चेत् सः तद् कष्टं माने युद्धनिमित्तं यत् युद्धनिमित्तः यः पराजयः सः पराजयः सोढुं योग्यः वर्तते, सोढव्यः वर्तते। अतः यद् कष्टं सोढव्यं वर्तते तद् कष्टम् उद्दिश्य तद् कष्टम् उद्दिश्य अपादानसंज्ञा न भवति, तत्र कर्मसंज्ञैव भवति। यथा शत्रून् पराजयते, तो शत्रून् पराजयते इत्यत्र अभिभवति इत्यर्थः। अग्रे लिखितं किम्? अभिभवति, अर्थात उत्कर्षं प्राप्नोति। यः योद्धा शत्रून् पराजयति सः किं करोति? अर्थात उत्कर्षं प्राप्नोति, अभिभवं प्राप्नोति। अतः अत्र संप्रदान संज्ञा न भवति, किंतु कर्म संज्ञैव भवति। तो शत्रून् पराजयति इति। अग्रिमं सूत्रमस्ति पराजयेः रसोढः। नहीं, अग्रिमं सूत्रमस्ति वारणार्थानाम् ईप्सितः। अत्र वारणार्थानाम् ईप्सितः इति सूत्रे पदद्वयं वर्तते। एकं पदमस्ति वारणार्थानाम्, अपरंच पदमस्ति ईप्सितः। तो वारणार्थानाम् इत्यत्र व्रियवर्णे वारणे इति धातुः वर्तते चुरादिगणे, अतः तस्य रूपं भवति वारयति। अतः वारणार्थानां वारणम् एव अर्थः यस्य सः वारणार्थः, तेषां वारणार्थानाम् अर्थात येषां धातूनाम् अर्थः वारणार्थः विद्यते। वारणार्थकाः ये धातवः सन्ति, तेषां धातूनां प्रयोगे ईप्सितस्य क्रियाजन्य फलाश्रयस्य, ईप्सितत्वं नाम अत्र क्रियाजन्य फलाश्रयः। तत्र मया कर्तुरीप्सिततमं कर्म इति सूत्रं न पूर्वम् अहम् अध्यापितवान् अस्मि। अतः भवन्तः ईप्सित पदस्य मन्ये सम्यक्तया अर्थं न जानन्ति, अतः इदानीम् उपस्थापयामि। आप धातोः सम्बन्धार्थः, सम्बन्धार्थकात् आप धातोः इच्छा अर्थे सन प्रत्ययः भवति। तो आप सा इति जाते द्वित्वम्, अत्र लोपो अभ्यासस्य इत्यनेन सूत्रेण लोपः भवति। आप ज्ञाप धाम ईति इत्यनेन सूत्रेण ईत्वे सति ईप्स इति भवति। ईप्स इत्यस्मात् धातोः कर्मणि अर्थे अक्ता प्रत्ययः। तो ईप्स ता आर्धातुकस्य बलादेः इत्यनेन सूत्रेण इडागमः, अथ च आतो लोपिति च इत्यनेन सूत्रेण ईप्स इत्यतः सकारोत्तरवर्ती अकारस्य लोपे सति ईप्सितः इति भवति। तो ईप्सितः इत्यत्र एका प्रकृतिः वर्तते, आप प्रत्ययश्च वर्तते सन, पुनश्च ईप्स इति प्रकृतिः वर्तते, प्रत्ययश्च वर्तते अक्ता प्रत्ययः। तत्र आपधातोः यतः आपधातोः सम्बन्धः अर्थः, अतः स च सम्बन्धः फलाश्रयत्वरूपः। सन प्रत्ययस्य अर्थः इच्छा वर्तते, अतः फलाश्रयत्व प्रकारिका इच्छा। यतः सविषयक धातूनां समभिव्यहारे कर्मणि प्रत्ययानां विषयता अर्थः भवति, अतः अत्र अक्ता प्रत्ययार्थः विषयता उद्देश्यता रूप, अतः फलाश्रयत्व प्रकारक इच्छोद्देश्यः अयम् अर्थः भवति ईप्सित पदस्य। तो वारणार्थानाम् अर्थात्
वारणम एव अर्थः एषान्ते वारणार्थाः तेषां वारणार्थानां धातूनां योगे किं भवति अपादान संज्ञा कुत्र ईप्सितः ईप्सितः अर्थात किं भुक्तं मया फलाश्रयत्व प्रकारक इच्छा उद्देश्यस्य फलाश्रयत्व प्रकारका या इच्छा तद उद्देश्यस्य कर्म तद उद्देश्यस्य अपादान संज्ञा भवति यथा यतः इच्छा चेतन वृत्तिरेव वर्तते अचेतने इच्छा न भवति चेतने एव ईप्सा भवति अचेतने कदापि ईप्सा न भवति अतः एवंच अत्र ईप्सा यतः चेतने एव ईप्सा संभवति अतः अत्र कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयत्व प्रकारक इच्छोद्देश्यस्य अपादान संज्ञा भवति कर्तृवृत्ति कर्ता एव गृह्यते तथा फलाश्रयत्व प्रकारक इच्छोद्देश्यः कस्य फलाश्रयत्व इच्छोद्देश्यः तो कर्तुः इत्यस्य अतः कर्तृवृत्ति फलाश्रयत्व प्रकारिका कर्तृवृत्ति या इच्छा तद इच्छया फलाश्रयत्व प्रकारिका या इच्छा तद उद्देश्यः यह भविष्यति तस्यैव अपादान संज्ञा अनेन सूत्रेण क्रियते अर्थात क्रियाजन्य फलाश्रयः क्रियाजन्य फलाश्रयः क्रिया च कुत्र भवति कर्तरि एव भवति तो कर्तृनिष्ठाया क्रिया तद क्रियाजन्यं यत् फलं तद फलस्य यः आश्रयः तदाश्रयस्य अपादान संज्ञा भवति किंतु कुत्र भवति वारणार्थानां धातूनां योगे प्रायः सर्वेषु सूत्रेषु प्रयोगे योगे इत्यादयः शब्दाः आगच्छन्ति पुनः पुनः जनाः उच्यन्ते यद एतेषां प्रयोगे तर्हि प्रयोगे इत्यस्य किं तात्पर्यं भवति एकस्मिन् स्थले तात्पर्यं कथयामि तदवत् प्रत्येकस्मिन् अपि स्थले प्रयोगे इत्यस्य अर्थः ज्ञातव्यः भवति ये ज्ञातव्यो भविष्यति वा तो प्रकृते यथा वारणार्थानां धातूनां योगे वर्णार्थानां धातूनां प्रयोगे अर्थात इतनेन किं तात्पर्यम् आगच्छति कि वारणार्थकः यः धातुः तद्धातुना निष्पन्नं यत् क्रियावाचकं पदं तद क्रियावाचक पद घटितं यद वाक्यं तद वाक्य घटकीभूतो यः धातुः तद्धात्वर्थ यः व्यापारः तद व्यापारजन्य फलाश्रयस्य अपादान संज्ञा एवमेव प्रत्येकस्मिन्नपि स्थले एवं भूतः एव अर्थः कर्तव्यः भवति प्रकृते एकवारं पुनः उच्यते यद् वारणार्थकः यः धातुः तद्धातु निष्पन्नं यत् क्रियावाचकं पदं तद पद घटितं यद वाक्यं तद वाक्य घटकीभूतः यः धातुः तद्धात्वर्थः यः व्यापारः तद व्यापारजन्यं यत् फलं तद फलाश्रयस्य अपादान संज्ञा भवति एवमेव अन्यस्मिन् सूत्रे जैसे पराजय रसोडः परापूर्वक जयते प्रयोगे अत्रापि प्रयोगे इति शब्दः आगतः तो तत्रापि तथा भूतः एव अर्थः कर्तव्यः भवति यद् पर उपसर्गक यो जी धातुः तद्धातुना निष्पन्नं यत् क्रियावाचकं पदं पराजयते इति पदं तत् पद घटितं यद वाक्यं शत्रून् पराजयते इति तद घटकीभूतः यः धातुः पर उपसर्गक जी धातु एवमेव सर्वत्र अर्थः कर्तव्यः तो प्रकृते किमागतं यद् वारणार्थको यो धातुः तद्धातु निष्पन्नं क्रियावाचकं यत् पदं वारयति इति पदं तद घटकीभूतं यद्वाक्यं ययेभ्यः गां वारयति इति वाक्यं तद घटकीभूतं वाक्यं किमस्ति तद घटितं यद्वाक्यं किमस्ति यवेभ्यः गां वारयति इति वाक्यं तद्वाक्यस्य घटकीभूतौ यो धातुः वारि धातुः तद्धात्वर्थः यः व्यापारः
तादृश व्यापारजन्यम यत् फलम तद फलाश्रयस्य अपादान संज्ञा भवति। पूर्वम लक्षणे लक्षणस्य लक्ष्ये संगमनं क्रियते। यवे देवदत्तः यवेभ्यः गां वारयति। अत्रापि एकः प्रसङ्गः अस्ति यद् एकस्य जनस्य गावाः सन्ति अथ च अपरस्य जनस्य यवाः सन्ति। तो यवाः अर्थात क्षेत्रे यवाः सन्ति। क्षेत्रम नाम जिस खेत में धान बोया हो उसको कहेंगे यव क्षेत्र। जिस खेत में उड़द बोया हो उसको कहेंगे मास क्षेत्र। इसी तरह तो क्षेत्र से तात्पर्य यहाँ यही समझना चाहिए कि अगर कोई मास क्षेत्र कहता है, कोई यव क्षेत्र कहता है, कोई अन्य कोई क्षेत्र किसी धान्य व्रीहि क्षेत्र कहता है, किसी अन्य विशेष को लेकर के अन्य विशेष पद का समायोजन करके यदि क्षेत्र शब्द का उपादान करता है तो उसको यह समझना चाहिए कि उस खेत में इस नाम की फसल बोई हुई है, वपन किया गया है इस फसल का। तो एकस्य गावाः सन्ति एकस्य चास्ति यवक्षेत्रम। तो यस्य यवक्षेत्रम अस्ति तस्य यवाः ईप्सिताः इष्टाः सन्ति और यस्य च गावः सन्ति तस्य गावाः इष्टाः सन्ति। तो तत् एवं सति यः अस्ति देवदत्तः सः देवदत्तः गां वारयति। कस्मात् वारयति? यवक्षेत्रात् वारयति। देवदत्तस्य गावः सन्ति और अन्यस्य सन्ति यवक्षेत्राः। तो देवदत्तः यवक्षेत्रात् गां वारयति इति। अतः देवदत्तः यवेभ्यः गां वारयति इत्यत्र यवेभ्यः गां वारयति इत्यत्र किमस्ति? वारणार्थक धातुः अस्ति वारि धातुः। तद्धातु निष्पन्न क्रियावाचकं पदं वारयति इति पदं तद्घटितं वाक्यं विद्यते देवदत्ता यवेभ्यः गां वारयति इति वाक्यं। तद्वाक्यस्य घटकी भूतो धातुः वारि धातुः। तद्धात्वर्थः यः व्यापारः। वारि धातुः अर्थः अस्ति उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः। तो उत्तरदेश संयोगानुकूल व्यापारा भावानुकूल व्यापारानुकूल व्यापारा नहीं, उत्तरदेश संयोगानुकूल व्यापारा भावानुकूल व्यापारः। तो व्यापारा भावानुकूल व्यापारः यः द्वितीयः व्यापारः अस्ति तद् व्यापारः विद्यते देवदत्ते। तद् व्यापारजन्यं फलम् उत्तरदेश संयोगानुकूल व्यापाराभाव। तत्र व्यापाराभाव रूपं फलं कुत्र विद्यते? तो व्यापाराभाव रूपं फलं विद्यते यव इत्यत्र। अर्थात गो की प्रवृत्ति हो रही है और उस जो गो की प्रवृत्ति है उस प्रवृत्ति का अभाव कर रहा है। किससे कर रहा है? तो यव क्षेत्र से कर रहा है। तो व्यापाराभाव जो व्यापाराभाव है उस व्यापाराभाव जिसका जिससे कर रहा है अर्थात यस्मात् यस्य। तो यव क्षेत्रात् गां वारयति। अतः जो यव क्षेत्र है यव क्षेत्रस्य अपादान संज्ञा पंचमी च भवति। अतः यवेभ्यः गां वारयति इति। अत्र